प्यारे भक्तों, विष्णु जी को यह संसार पालनहार भगवान के रूप में जानता है। विष्णु जी हर व्यक्ति का भरण पोषण करते हैं। ऐसा माना जाता है कि जो व्यक्ति विष्णु भगवान की प्रतिदिन पूजा अर्चना एवं उनके मंत्र का जाप करे, उस व्यक्ति के जीवन में कभी गरीबी, किसी प्रकार की बीमारी या कोई भी ऐसा दुख नहीं देखना पड़ता जिससे व्यक्ति अपने जीवन में परेशान हो। आज हम आपको भी भगवान विष्णु जी को प्रसन्न करने वाला एक ऐसा अचूक मंत्र सुनाने वाले हैं, जिस मंत्र का यदि आप प्रतिदिन भगवान विष्णु के आगे जाप करें तो आपकी जीवन की हर समस्या का निवारण इस मंत्र से हो जाएगा। संतान की प्राप्ति होगी, परिवार में सुख शांति होगी, हर प्रकार की बीमारी ठीक होगी। जीवन में यदि कोई ऐसा संकट है जो किसी को बता नहीं सकते तो वह भी दूर होगा। बस आपको भगवान के इस मंत्र का जाप प्रतिदिन 108 बार अवश्य रूप से करना है। यदि किसी कारण से ऐसा लगे कि मंत्र को जाप करने में असमर्थ हैं तो भी घबराने की आवश्यकता नहीं है। केवल अपने मोबाइल में लगाकर इस मंत्र को 108 बार प्रतिदिन चलाएं। इस मंत्र को जितना अधिक आप रोज सुनेंगे उतना अधिक यह मंत्र आपकी हर मनोकामना को पूर्ण करेगा। तो चलिए इस मंत्र की शुरुआत करते हैं। जीवने सदात्माशीर्वादं स्थाप्यतु। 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 जीवने सदात्माशीर्वादं स्थाप्यतु।
जीवने सदात्माशीर्वादं स्थापयतु। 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 जीवने सदात्माशीर्वादं स्थापयतु।
जीवने सदात्माशीर्वादं स्थापयतु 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 जीवने सदात्माशीर्वादं स्थापयतु
जीवने सदात्माशीर्वादं स्थापयतु। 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 जीवने सदात्माशीर्वादं स्थापयतु।
जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु।
जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु।
जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु।
जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु।
जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु।
जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु।
जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु। जीवने सदात्माशीर्वादं स्थापयतु।
जीवने सदात्माशीर्वादं स्थापयतु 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 जीवने सदात्माशीर्वादं स्थापयतु